त्रयोवाच शेयं भगवतो माया जन्मयेन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुत बन्धनं यदर्थेन विनामस्य पुंसात्मविपर्जयः प्रतीयत उपद्रष्टु स्वशिरच्छेदनादिकः यथा जले चन्द्रमसः कम्पादिस्तत्कृतो गुणः दृश्यते सन्नपि द्रष्टुरात्मनोनात्मनो गुणः शवै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिहं यदेन्द्रियपरामोतं द्रष्टात्मनि परे हरौ विलीयन्ते तदा क्लेशाः संसुप्तस्यैव कृत्स्नसः अशेष संक्लेश समं विधत्ते गुणानुवादश्रवणं मुरारिः कुतः पुनस्तत्चरणारविन्दं परागसेवारतिरत्नलब्धा। श्री कृष्ण गोविंद हरे मुरारे नाथ नारायण वासुदेव।